నారాయణీయం దశకం 81 స్నిగ్ధాం ముగ్ధాం సతతమపి తాం లాలయన్ సత్యభామాం యాతో భూయః సహ ఖలు తయా యాజ్ఞసేనీ వివాహం పార్థప్రీత్యై పునరపి మనాగాస్థితో హస్తిపుర్యాం శక్రప్రస్థం పురమపి విభో సంవిధాయ గతో భూః భద్రాం భద్రాం భవదవరజాం కౌరవేణాద్యమానాం त्वद्वाचा तामहृतकुहनामस्करी शक्रसूनुः तत्र क्रुद्धं बलमनुनयन् प्रत्यगास्तेन सार्धं शक्रप्रस्थं प्रियसखमुदे सत्यभामा सहायः तत्र क्रीडन्नपि च यमुना कूलदृष्टां गृहीत्वा तां काळिन्दीं नगरमगमः काण्डव प्रीणिताग्निः भ्रातृत्रस्तां प्रणयविवसां देवपैतृष्वसेयीं राज्ञां मध्ये सपदि जहृषे मित्रविन्दामवन्तीं सत्यां गत्वा पुनरुदवहो नग्नजिन्नन्दनां तां बद्ध्वा सप्तापि च वृषवरां सप्तमूर्तिर्निमेषात् भद्रां नाम प्रददुरथते देवसन्तर्दनाद्याः तत्सोदर्यां वरद भवतः सापि पैतृष्वत्सेयी पार्दाद्यैरप्यकृतल वनं तोयमात्राभिलक्ष्यं लक्ष्यं चित्वा स परमवृथा लक्ष्मणां मद्रकन्याम् अष्टावेवं तव समभवन् वल्लभास्तत्र वे मध्ये शुश्रोतत्वं सुरपतिगिरा भौमदुष्टेष्टितानि श्रुतायातं पक्षि प्रवरमधिरूढस्त्वमगमो वहन्नङ्के भामा मुपवनमिवारातिभवनं विबिन्दन् दुर्गाणि त्रुटितभृतनाशोणितरसैः पुरं तावत् प्राग्ज्योतिषमकुरुथाः शोणितपुरं मुरस्त्वां पञ्चास्यो जलधिवनमद्यादुदपतत् सचक्रे चक्रेण प्रदलितशिरा मंक्षु भवता चतुर्दं तैर्धं ताव वलपति बिरिन्धान समरं रथाङ्गेन चित्वा नरकमकरोऽस्तीर्न नरकं स्तुतो भूम्या राज्यं सपति भगदत्येस्य तनये गजं चैकं दत्त्वा प्रजिघयिथ नागान् निजपुरीं कलेनाबद्धानां स्वगतमनसां षोडश पुनः सहस्राणि स्त्रीणाम् अपि च धनराशिं च विपुलम् भौमापावृतकुण्डलं तदिदिते दातुं प्रयातो दिवं शक्रादैर्महितसमं दयितया द्युस्त्रीषु दत्तह्रिया रुद्ध्वा कल्पतरुं वृषा विपतितं जित्वेन्द्रमभ्यागमः तत्तु श्रीमददोष ईदृश इति व्याख्यातुमेवाकृताः कल्पद्रुं सत्यभामा भवनभुवि सृजन् व्यष्टसाहस्रयोषाः स्वीकृत्य प्रत्यगारं विहितबहुवपुर्लालयन् केलिभेदैः आचर्या नारदालोकिता विविधगतिस्तत्र तत्रापि गेहे भूयः सर्वासु कुर्वन् दश दश तनयान् पाहि वातालये स नारायण अखिल गुरो भगवन् नमस्ते।